इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः कृष्णप्रसादः। आदौ मुख्य वार्ताः। उत्तराखण्ड गोवा राज्ययोः विधानसभा निर्वाचनस्य एकस्मै एव चरणाय उत्तरप्रदेशस्य च द्वितीय चरणाय प्रचाराभियानं ह्यः समाप्तम्। भारतीय जनता पार्टीति दलेन उत्तरप्रदेशस्य विधानसभा निर्वाचनाय नवानां प्रत्याशिनाम् अपि चैका सूचिः प्रसारिता। केन्द्रप्रशासनेन उक्तं यत् कर्णाटके केषुचित् शैक्षणिक संस्थानेषु निर्धारित गणवेश विषये अन्यदेशानाम् आपत्तिजनिकाः टिप्पण्यः अस्वीकार्याः सन्ति। अपि च विश्व आकाशवाणी दिवसावसरे अद्य आकाशवाणी सप्तहोरात्मकस्य टॉक एथॉन इत्याख्यं सांवादिकं कार्यक्रमं प्रसारयिष्यति। प्रियाः श्रोतारः, कोरोना महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम्। अतः भवन्तः प्रार्थ्यन्ते यद् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सुरक्षा नियमाश्च दृढतया पालयन्तु। अथ वार्ताः विस्तरेण। उत्तराखण्ड गोवा राज्ययोः विधानसभा निर्वाचनस्य एकस्मै एव चरणाय उत्तरप्रदेशस्य च द्वितीय चरणाय प्रचाराभियानं ह्यः समाप्तम्। एतेषु चरणेषु उत्तराखण्डस्य सप्ततिः, गोवायाः चत्वारिंशत्, उत्तरप्रदेशस्य च पञ्चपञ्चाशत् विधानसभा आसन्देभ्यः सोमवासरे मतदानं भविष्यति। गोवायाः चत्वारिंशत् सदस्यानां विधानसभायै एकोत्तरत्रिशतं प्रत्याशिनः नैर्वाचनिक समराङ्गणे संघर्षाय सन्नद्धाः सन्ति। एतेषु अशीतिसंख्याकाः प्रत्याशिनः निर्दलीयत्वेन प्रतिभागित्वं कुर्वन्तः सन्ति। गोवायाः मुख्य निर्वाचनाधिकारिणा कुणालेन उक्तं यत् राज्ये ह्यः संध्यायां षड्वादनतः सोमवासरस्य संध्यायाः षड्वादनान्तं निषेधाज्ञा भविष्यति। उत्तरप्रदेश विधानसभा निर्वाचनस्य अपि द्वितीय चरणस्य मतदानाय प्रचाराभियानं ह्यः समाप्तम्। चरणेऽस्मिन् सोमवासरे राज्यस्य नवानां जनपदानां पञ्चपञ्चाशत् विधानसभा आसन्देभ्यः सोमवासरे मतदानं भविष्यति। राज्ये सप्त चरणेषु निर्वाचनानि कारयन्ते। एतन्मध्ये शेषानां चरणानां निर्वाचनाय अपि प्रचाराभियानं द्रुततां भजते। वरिष्ठः भाजपादलनेता देशस्य प्रधानमन्त्री च श्री नरेन्द्र मोदी ह्यः कन्नौज जनपदे जनसभां सम्बोधितवान्। सः विपक्षस्य आलोचनां कुर्वन् उक्तवान् यत् राज्ये प्राप्तनीयैः सर्वकारैः विकासेति विषये केवलं स्वपरिजनानाम् एव विकासो विहितः। तेनोक्तं यत् कन्नौज क्षेत्रस्य सुगन्धोद्योगः वंशवादिनः विचारवतां दलानां त्रुटिपूर्णानां नीतीनां परिणामः वर्तते। एतैः दलैः भ्रष्टाचारेण, भ्रष्टकार्यैश्च उद्योगमिमं कुख्यातिः दत्ता। परं भारतीय जनता पार्टीति दलेन कन्नौजस्य सुगन्धोद्योगं वैश्विकी ख्यातिः प्रदीयते। भारतीय जनता पार्टीति दलेन उत्तरप्रदेशस्य विधानसभा निर्वाचनाय नवानां प्रत्याशिनाम् अपि चैका सूचिः प्रसारिता। कालीचरण राजभरः जहूराबाद निर्वाचन क्षेत्रस्य प्रत्याशी भविष्यति। अस्मादेव क्षेत्रात् सुहेलदेव भारतीय समाज पार्टीति दल प्रमुखः ओम प्रकाश राजभरः स्वभाग्यं परीक्षते। एतन्मध्ये कांग्रेस दलस्य लड़की हूं लड़ सकती हूं अभियानाय प्रामुख्येन प्रचारिता पल्लवी सिंहः अद्य लखनऊ नगरे भारतीय जनता पार्टीति दले समाविष्टा। इतः पूर्वं प्रियंका मौर्यः, वंदना सिंहश्चापि दलेस्मिन् आगतवत्यौ स्तः। केन्द्र प्रशासनेन उक्तं यत् कर्णाटके केषुचित् शैक्षणिक संस्थानेषु निर्धारित गणवेश विषये अन्यदेशानाम् आपत्तिजनिकाः टिप्पण्यः अस्वीकार्याः सन्ति। देश मन्त्रालयेन उक्तं यत् भारतस्य आन्तरिक विषयेषु उद्वेलितकरं वक्तव्यं स्वागतयोग्यं नास्ति। मन्त्रालयेन कर्णाटके केषुचित् शिक्षा संस्थानेषु गणवेशमुद्दिश्य कैश्चित् देशैः कृतप्रलापमुद्दिश्य एतद् विदेश मन्त्रालयस्य प्रवक्त्रा अरिन्दम बागचिना उक्तम्। विश्व आकाशवाणी दिवसावसरे अद्य आकाशवाणी सप्तहोरात्मकस्य टॉक एथॉन इत्याख्यं सांवादिक कार्यक्रमं प्रसारयिष्यति। कार्यक्रमेऽस्मिन् आकाशवाण्याः महत्वविषये जनान् संसूचयितुं संचारमाध्यमेषु च आकाशवाण्याः प्रचाराय फरवरी मासस्य त्रयोदशतालिकायां दिवसोऽयं परिपाल्यते इति वार्ताः।